मानसवर्जनः पवित्रेण विचर्षणिः तत्त्वोदास पुनातु मां पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेद पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने कृत्वा क्रतोकं रणो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे भाभ्यां देव सविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनुवो वेदपृष्ठाः तया मदन्तस्सधमाद्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो पादप्राणेन शिरोमयो भोः त्या वा पृथिवी पयसापयोभिः तदावरी यज्ञे मा पुनीताम् बृहद्भिः सविदस्त्रिभिः परिशिष्टैर्देवमन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनताम् येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणाम् इदं ब्रह्म पुनीमहे यप्पावमानीरध्येति ऋषिभिः सम्भतकं रसं सर्वगं सपोदमश्नाति सुदितं मातरिश्वना पावमानेर्य अध्येते ऋषिभिः सम्भतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्ययनेः सुदुघाहि वयस्वतीः ऋषिभिः सम्भृतोरसः ब्राह्मणे समृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्ययनेः सुदुघाहि घटश्रुतः ऋषिभिः सम्भृतोरसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा येन सहस्रधारेण पावमान्यः पुनन्तु प्राजापत्यं पवित्रं सदाद्यामगं हिरण्मयं येन ब्रह्मविदो वयं बोधं ब्रह्म पुनीमहे इंद्रस्वनेते सहमा पुनातो सोमस्वस्त्या वरुणः समीच्या इमो राजा प्रमणाभिः पुनातु मा कातवेदामोर्जयन्त्या पुनातो भोद्भवस्वः तच्छंयोरावृणीमहे कातुं यज्ञायां कातुं यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं सन्नास्तद्विपदे सञ्चदष्पदे ॐ शान्ति शान्ति शान्तिः। అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మిగింట నలరు పొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మిగింట నలరు పొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మిగింట నలరు పొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మిగింట నలరు महेन्द्र
ब्रह्मकल्पं ब्रह्मादि वेदायस्तप्रावरोणो सत्यौजाः इंद्रो ओषधो ओजा रुद्रो ओजदेवाः प्रियङ्करत्रयत्तरभोजत्तर इंद्रसवज्रो ओषधे रामेरुध्य अग्निपदधर्मास्पदित्यशानो अग्निपदधर्मास्पदेः आचच्च विषो वेदस्वाहा सूर्यस्तरस्वभिर्यतत्त्वगाधजातानां मध्यमेत्याय सवित्रा प्रातवित्रा सरस्वत्या वाचा अष्टारोपे पोटामधिपरिन्द्रेणास्मै वितर्वप्रसौत्तो सवित्रा प्रातवित्रा सरस्वत्या वाचा अष्टारोपे पोटामधिपरिन्द्रेणास्मै बृहस्पतिना ब्रह्मणावरोणेनो जाताग्निना तेजसा सोमेन राज्ञा विष्णुना देवता जातसंयमं यज्ञं विष्णुमाप्रमाणि अश्वभ्यां पच्चसरस्वत्ते पच्चस्वेन्द्राय सूत्राम्ने पच्चस्व वायोपूत पवित्रेण पत्यं गोमोदिश्रुतः इन्द्रध्वजज्जसकः विविधङ्गयवामन्दयवं यज्जदादाञ्जानपूर्वं वियोजा इहे हेषाङ्गनयवोजानाने वर्गितो नमा उत्कन्न जग्मः पयामरेहेतो दुष्टभ्यां द्वादरद्वत्तेन्द्रायत्वा रुद्राम्ने युवग्धसुरावामत्यना नमोजा दुरेदता विपानादो वत्पते इन्द्रं कर्मद्धावतम् पुत्रमेव पितराश्चराभेन्दावदन्ताद्वै अर्धक्कधनाभिः यत्सुरापं व्यपेवत्तदेभिः सरस्वतीत्तामकवन्नविष्णक ज्ञानप्रथमं मनस्तत्त्वाजातपिता धियाः अग्नेऽञ्जोदरेणजायाद्या भारतेन मनाथ वयं देवस्यातपितोत्सवे स्वर्गजाय सत्याः युक्ताजातपिता देवान् स्वर्गो धिया दिवं जगज्योतिकरिष्टतस्या पिता प्रसोपादितान् जदेवनाविदयन्ते दियो विप्राविप्रस्य प्रगतो वेपत्यताः यहोत्रादेवजनाविदेकजन्मये देवस्यादविदपरिष्टदेः देवां ब्रह्मा पूर्वं नमो सर्वश्लोकाय दवत्ते एव दूरेः शृण्वन्तवित्ते अमदत्तपुत्रा आये धामा दिव्यानि दत्तः यस्य प्रयाणमन्वर्णयत्य यस्यैवस्या महिमा नमो जद यप्पास्तेवाने ममेतयेतदोरजाग्देवस्ता पितामाहित्वना देवादविदप्रथोपयज्ञं प्रथोव यज्ञपादं भगाज दिव्योगं सर्वक्षेतपोक्षेतन्न पुनादवाचस्पतर्वाचन्न स्वदत मन्नो देवदवितर्यज्ञं प्रणाय देवाव्यग्धकविदग्धसत्राजितं धनजिदग्धस्वर्जितम् सुजास्तो मङ्गलसमन्त्रगायत्रेणारतं धरं मृगद्गायत्रवत्तनि स्वाहा देवश्चत्वादवितप्रादवेश्वरार्बाहुभ्यां पोष्पास्ताभ्याम् आदादेगाय चन्ददाङ्गरत्वप्रदव्या तदत्तादग्निं पोरेष्ठामङ्गरत्वदाभरा श्रेष्ठोभेणश्चन्दासाङ्गरत्वद अभ्रेरथिनार्यासत्वया वयमग्निङ्गदाके मकनेतं सदस्ताजागतेरच्छन्दासाङ्गरस्वते प्रतोऽर्थं वाजन्नाद्रावरिष्ठामनोसंवदं दिविते जन्मा परममन्तरिक्षेतवनाभिपृथिव्यामुदयो निरुते जाथा राधाभं जपमत्मन्यामे वृषन्वतो अग्निं वरन्दमत्मजम् योगे योगे तवत्तारं वाजे वाजे हवामहे तका इन्द्रामुदये ततोर्वण्यकावक्कामनसत्ते रुद्रस्वगानावृत्तं मयो भूरेः पूर्वन्तरिक्षं वेः स्वस्तिकौ योजरभाजानि कण्वन्वोट्टादयुजातक दिव्या तदत्तादग्निं भोरेष्टामङ्गलस्वदाभार अग्निं भोरेष्टामङ्गलस्वदज्जमो अग्निं भोरेष्टामङ्गलस्वद्भारिष्यामः आन्वाक्यरुडधामङ्गमङ्गदन्वानि प्रथमो जातवेदाः
अनसूर्यस्य पुरुत्राजा ऋत्वेर्नद्या वा पृथिवी आददन्त आगत्य भाज्यद्वा आनग् सर्वामधो विदो नुते अग्निज्ञ सदत्ते महदचक्षुरानते कषदे आक्रम्य वाजन् पृथिवीमग्निमित्य रुचात्वम् भूमेरोत्यायानोत्रोहयदक्कने मतं वयं योत्ते पृष्ठं पृथिवी सदत्तमात्मान्तरिक्षग् समुद्रो योनिः विद्याय चक्षुरात्वमदष्टपदं नतः उग्रां महते सौभागजात्मादात्तानाद्रविणोदावाजन् वयं गच्छामः समतो पृथिव्याय यङ्कन् योस्ते पृष्ठं पृथिवी सदत्तमात्मान्तरिक्षग् समुद्रो योनिः विद्याय चक्षुरात्वमदष्टपदन्नतः उत्क्राममहते सौभागजात्मादात्तानाद्रविणोदावाजन् अयगज्जामसमतो पृथिव्या अग्निं खनन्त उपस्थे अस्याः उदक्रमेन्द्रविणोदावाञ्जर्वाकस्तलोकगतकृतं पृथिव्याम् अदक्कणमदुपदेकमग्निगस्वरुहानाधिनाकमुत्तमाम् आत्वा जघर्मणदागतेन प्रतिष्ठयन्तं वानानि विश्वा कृतन्ते रत्तवजात मृगन्तं वजट्टमन्नैरपथं प्रधानम् आविश्वदप्रत्यञ्जं विकर्म रक्तदावनादादज्योषेत मर्यश्रेष्मकजद्धरेण अग्निर्नाभिमृतेदन्वाजत्पुराणः परिवाजापतिकविरक्तिर्हव्यान्यक्रमेत् तथात्रात्राणि दाशुषे हरित्वाज्ञे पुरं वयं विप्रगदगद्धीमहि ऋषध्वरेणं दिवे दिवे भेत्तारं बङ्गुरवताम् तमग्नेत्यवित्तमाचक्षरत्तमत्वत्तमत्वानत्वरि तं वनेभ्यत्तमोरादेभ्यत्तन्तडाण्ड्रपतेजाजदेः देवस्यत्वादवेदप्रादवेश्वरान्बाहुभ्यां गोष्ठास्ताभ्यां पृथिव्या तदत्तादग्निम्बोरेष्यामङ्गरस्त्वत्कानामि योजष्पन्दं त्वाग्नेयप्रदेकमजद्रेण भानुनादेज्जातम् इवं प्रजाभ्यो हिग्गसन्तं पृथिव्या तदत्तादग्निम्बोरेष्यामङ्गरस्त्वत्कानामः अपां पृष्ठमादयोनेरग्नेस्तामुद्रमपि तप्पिण्वामानं वर्धमानो महावाचपत्कारे दिवो मात्रायावरिम्ना प्रादस्वा कर्मादस्तो वर्मादस्तोच्छिद्रेव गुले बुभे यजस्वते संवादातां प्रथमग्निम्बोरेष्यं संवादाताग्दस्वर्विदा समेते उराधात्मना अग्निमन्तर्भारिष्यन्ते ज्योतिष्पन्तमजस्रमित् पुरीष्योदविश्वभार अथर्वात्वा प्रथमो निरामन्तदग्ने त्वामग्ने पुष्कारादद्धर्वा निरामन्तत मूर्ध्वा विद्वज्जवागताः तमुत्वादध्यङ्गिषपुत्र एद अथर्वणः ग्रहणं पुरन्दरं तमुत्वापात्यवृषासमेदेदत्स्युहन्तावं धनञ्जयज्ञरणे रणे ईदाहो दत्तवो लोके जिगत्वान्तदया यज्ञज्ञोकतत्तयोनो देवावीर्देवानविदायजास्यज्ञे प्रगत्यजामाने वयोदाः गोदाहो दशदाने विदानस्य दिवादश्चक्राः अब्धवरदब्रह्मधर्मजगत्रं भरतुजे यज्ञो अग्निः अग्नेदत्तमहाउराधिरोजस्वते भवितामः ध्रुवमग्ने अरुषं निजप्रादर्शदर्शतम् आयुः दधाति पुरस्तात् वृक्षस्य अवनीयैत्यवनीयः इति आहुः पुरस्तात् हि आयुषः भुङ्क्ते मध्यतः अवनीयैत्यवनीयः इति आहुः मध्येन हि आयुषः भुङ्क्ते उत्तरार्ध इत्युत्तरार्धे अवनीयैत्यवनीयः इति आहुः उत्तमेनेत्युतुतमेन हि आयुषः भुङ्क्ते वैश्वदेव्यामिति वैश्वदेव्यां ऋचिसस्यमानायाम् अवेति नयति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्राजाः प्रजास्विति प्राजासु एव आयुः दधाति यज्ञेन वै देवाः सुवर्गमिति सुवहागं लोकम् आयन्ते अमन्यन्त मनुष्याः नः अन्वा भविष्यन्तीत्यनु
आभविष्यन्ति इति ते संवत्सरेणेति संवत्सरेण योपयित्वा सुवर्गमिति सुवहागं लोकम् आयन्नेतं ऋषयः ऋतुग्रहैरित्यऋतुग्रहैः एव अनुप्रेति अजानन्ने यद् ऋतुग्रहा इत्यऋतुग्रहाः गृह्यन्ते सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्राज्ञाति द्वादशा गृह्यन्ते द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरस्येति संवत्सरस्य प्रज्ञात्या इति प्राज्ञाति सः प्रथमौ गृह्येते इति सः उत्तमाविच्युतमौ द्वौ द्वाविधि द्वौ द्वौ ऋतु इति उभयतो मुखमित्युभयतः मुखं ऋतुपात्रमित्युऋतुपात्रम् भवति कः हि तद् वेद यतः ऋतूनां मुखं ऋतुना प्रेति इष्या इति षड् कृत्वा आह षड् वै ऋतवः ऋतून् एव प्रीणाति ऋतुभिरित्यऋतुभिः इति चतुष्पद इति चतुः पदः एव पशून् प्रीणाति द्विः पुनः ऋतुना आह द्विपद इति द्विपदः एव प्रीणाति ऋतुना प्रेति इष्या इति षट् कृत्वा आह ऋतुभिरित्यऋतुभिः इति चतुः तस्मात् चतुष्पाद इति चतुः पादः पशवः ऋतून् उपेति जीवन्ति द्विः पुनः ऋतुना आह तस्मात् द्विपाद इति द्विपादः चतुष्पद इति चतुः पदः पशून् उपेति जीवन्ति ऋतुना प्रेति इष्या इति षट् कृत्वा आह ऋतुभिरित्यऋतुभिः इति चतुः द्विः पुनः ऋतुना आह आक्रमणमित्याक्रमणम् एव तत् सेतुं यजमानः कुरुते सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्राज्ञाति न अन्यः अन्यम् अनुप्रेति पद्येत यत् अन्यः अन्यम् अनुप्रपद्येतेत्यनुप्रपद्येत ऋतुः ऋतुम् अन्विति पद्येत ऋतवः मोहुकाः स्युः प्रसिद्धमिति प्रसिद्धम् एव अध्वर्युः दक्षिणेन प्रेति पद्यते प्रसिद्धमिति प्रसिद्धं प्रतिप्रस्थातेति प्रतिप्रस्थाता उत्तरेणेत्युदुत्तरेण तस्मात् आदित्यः षड् मासः दक्षिणेन येति षड् उत्तरेणेत्युदुत्तरेण उपयाम गृहीत इत्युपयाम गृहीतः असि सकुं सर्प इति सर्पः असि अगुंहस्पत्यायेत्यगुंहः पत्याय त्वा इति आह अस्ति त्रयोदश इति त्रयः दशः मासः इति आहुतम् एव तत् प्रीणाति सुवर्गायेति सुमहागाय वै एते लोकाय गृह्यन्ते यत् ऋतुग्रह इत्यऋतुग्रहाः ज्योतिः इन्द्राग्नि इति इन्द्र अग्नि यद् ऐन्द्राग्नमित्यै इन्द्र अग्नं ऋतुपात्रेणेत्यऋतुपात्रेण गृह्णाति ज्योतिः एव अस्मै उपरिष्टात् दधाति सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्रज्ञाति ओजो भृतावित्योजः भृतौ वै एतौ देवानाम् यद् इन्द्राग्नि इति इन्द्र अग्नि यद् ऐन्द्राग्न इत्यै इन्द्र अग्नः गृह्यते ओजः एव अवेति रुन्धे वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्रजाः असौ आदित्यः शुक्रः यद् वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति तस्मात् असौ आदित्यः सर्वाः प्रजा इति प्रजाः प्रत्यङ् उदिति एति तस्मात् सर्वः एव मन्यते मां प्रति उदिति अगात् इति वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः
तेभ्यः वै प्रजा इति प्राजाः तेजः शुक्रः यद् वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति प्रजास्विति प्राजासु एव तेजः दधाति इन्द्रः मरुद्भिरिति मरुतुभिः सांविद्येनेति सांविद्येनामाध्यन्दिने सवने वृत्रम् अहन् यद् माध्यन्दिने सवने मरुत्वतीयाः गृह्यन्ते वार्त्रघ्ना इति वार्त्रघ्नाः एव ते यजमानस्य गृह्यन्ते तस्य वृत्रं जघ्नुषः ऋतवः अमुष्यन् सह ऋतुपात्रेणेत्यऋतुपात्रेण मरुत्वतीयान् अगृह्णात् ततः वै सः ऋतून् प्रेति अजानात् यत् ऋतुपात्रेणेत्यऋतुपात्रेण मरुत्वतीयाः गृह्यन्ते ऋतूनां प्रज्ञात्या इति प्राज्ञाति वज्रं वै एतं यजमानः भ्रातृयाय प्रेति हरति यत् मरुत्वतीयाः उदिति एव प्रथमेन यच्छति प्रेति हरति द्वितीयेन शृणुते तृतीयेन आयुधं वै एतत् यजमानः समिति कुरुते यद् मरुत्वतीयाः धनुः एव प्रथमः ज्यात् द्वितीयः इषुः तृतीयः प्रतीति एव प्रथमेन धत्ते एमीति सृजति द्वितीयेन विद्यति तृतीयेन इन्द्रः वृत्रं हत्वा परां परावतमिति परावतम् अगच्छत् अपेति अराधम् इति मन्यमानः सः हरितः अभवत् सः एतान् मरुत्वतीयान् आत्मस्मरणानित्या आत्मस्मरणान् अवश्यत् तान् प्राणमिति आत्मानं तृतीयेन आत्मस्मरणा इत्या आत्मस्मरणाः वै एते यजमानस्य गृह्यन्ते यत् मरुत्वतीयाः प्राणमिति प्राणम् एव प्रथमेन शृणुते अपानमित्यपानं द्वितीयेन आत्मानं तृतीयेन इन्द्रः वृत्रम् अहन् तं देवाः अब्रुवन् महान् वै अयम् अभूत् यः वृत्रम् अवधीत् इति तद् महेन्द्रस्येति महा इन्द्रस्य महेन्द्रत्वमिति महेन्द्र त्वं सह एतं माहेन्द्रमिति महा इन्द्रम् उद्धारमित्युदुहारम् उदिति अहरत वृत्रं हत्वा अन्यासु देवतासु अधीति यद् माहेन्द्र इति महा इन्द्रः गृह्यते उद्धारमित्युदुहारम् एव तं यजमानः उदिति हरते अन्यासु प्रजास्विति प्राजासु अधीति शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति यजमानदेवत्य इति यजमानदेवत्यः वै माहेन्द्र इति महा इन्द्रः तेजः शुक्रः यद् माहेन्द्रमिति महा इन्द्रं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति यजमाने एव तेजः दधाति अदितिः पुत्रकामेति पुत्रकामा आसाध्येभ्यः देवेभ्यः ब्रह्मोदनमिति ब्रह्मोदनम् अपचत् तस्यै उच्छेषणमित्युत्शेषणम् अदधुः तत् प्रेति आश्नात् सारेतः अधत्ता तस्यै चत्वारः आदित्याः अजायन्त सा द्वितीयम् अपचत् सा अमन्यत उच्छेषणादित्युत्शेषणात् मे इमे अज्ञता यद् अग्रे प्रादिश्यामीति प्राशिष्यामि इतः मे वसीयागुंसः जनिष्यन्ते इति सा अग्रे प्रेति आश्नात् सारेतः अधत्त तस्यै व्यर्थमिति विरुद्धम् आण्डम् अजायत सा आदित्येभ्यः एव तृतीयम् अपचत् भोगाय मे इदं श्रान्तम् अस्तु इति ते अब्रुवन् परं वृणामहे यः अतः जायाते अस्माकं सहायकः असत् यः अस्य
प्रजायामिति प्राजाया अमृध्यातये अस्माकं भोगाय भवात् इति ततः विवस्वान् आदित्यः अजायत तस्या वै इयं प्रजेति प्राजा यद् मनुष्याः तासु एकः एव वृद्धः यः यजते सः देवानां भोगाय भवति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः आदित्यान् अन्वाक्रमतेत्यनु आक्रमताते द्विदेवत्यानिति द्विदेवत्यान् प्रेति अवद्यन्त तान् न प्रतिप्रेति अयच्छन् तस्मात् अपीति वध्यं प्रपन्नमिति प्रापन्नं न प्रतिप्रेति यच्छन्ति तस्मात् द्विदेवत्येभ्य इति द्विदेवत्येभ्यः आदित्यः निरतिगृह्यते यत् उत्शेषणादित्युतु शेषणात् अजायन्त तस्मात् उत्शेषणादित्युतु शेषणात् गृह्यते तिसृभिरिति तिसृभिः ऋग्भिरित्रिग्भिः गृह्णाति माता पिता पुत्रः तत् एव तत् मिथुनम् उल्बं गर्भः जरायु तत् एव तत् मिथुनं पशवः वै एते यत् आदित्यः ऊर्ध्वदधि दध्ना मध्यतः श्रीणाति ऊर्जम् एव पशूनां मध्यतः दधाति सदातङ्केनेति सदा आतङ्केन मेध्यत्वायेति मेध्यात्वाय तस्मात् आमापक्वं दुहे पशवः वै एते यद् आदित्यः परिसृज्येति परिसृज्य गृह्णाति प्रतिरुध्येति प्रतिरुध्य एव अस्मै पशून् गृह्णाति पशवः वै एते यत् आदित्यः एषः रुद्रः यत् अग्निः परिसृज्येति परिसृज्य गृह्णाति रुद्रात् एव पशून् अन्तः दधाति एषः वै विवस्वान् आदित्यः यद् उपागुंसु सवन इत्युपागुंसु सवनः सः एतम् एव सोमपीठमिति सोमपीठं परिदिशये येति तृतीयसवनादिति तृतीयसवनात् विवस्वान् आदित्य एषः ते सोमपीठ इति सोमपीठः इति आह विवस्वन्तम् एव आदित्यं सोमपीठेनेति सोमपीठेन समिति अर्थयति या दिव्या वृष्टिः दया त्वा आश्रीणामि इति वृष्टिकामस्येति वृष्टिकामस्य श्रीणीयात् वृष्टिम् एव वेदि रुन्धे यदि ताजक प्रस्कन्दे दिदि प्रस्कन्दे एत् वर्षुकः वर्जन्यः स्यात् यदि चिरम् अवर्षुकः न साधयति असन्नात् हि प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते न अन्विति वषट् करोति यत् अनुवषट् कुर्यादित्यनु वषट् कुर्यात् रुद्रं प्रजा इति प्राजाः अन्ववसृजेदित्यनु अवसृजेत् न हुत्वा अन्विति ईक्षेत यत् अन्वीक्षेतेत्यनु ईक्षेत चक्षुः अस्य प्रमायुगमिति प्रामायुगं स्यात् तस्मात् न अन्वीक्षयित्यनु ईक्ष्यः अन्तर्यामपात्रेणेत्यन्तर्यामपात्रेण सावित्रम् आग्रयणात् गृह्णाति प्रजापतिरिति प्रजापतिः वै एषः यद् आग्रयणः प्रजानामिति प्राजानां प्रजननायेति प्रजननाय न साधयति असन्नात् हि प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते नान्विति वषट् करोति यद् अनुवषट् कुर्यादित्यनुवषट् कुर्यात् रुद्रं प्रजा इति प्राजाः अन्ववसृजेदित्यनु अवसृजेत् एषः वै गायत्रः देवानां यत् सविता एषा गायत्री लोके गृह्यते यद् आग्रयणः यद् अन्तर्यामपात्रेणेत्यन्तर्यामपात्रेण सावित्रम् आग्रयणात् गृह्णाति स्वात् एव येनं योनेः निवृत्ति गृह्णाति विश्वे रोचनो रोचमान शोभनः शोभमानः कल्याणः।
देवाः तदीयं सवनं न उदिति अयच्छन्नेते सवितारं प्रातः सवनभागमिति प्रातः सवनभागं सन्तं तृतीयसवनमिति तृतीयसवनम् अभिपरीति अनयन् ततः वै ते तृतीयं सवनम् उदिति अयच्छन् यत् तृतीयसवन इति तृतीयसवने सावित्रः गृह्यते तृतीयस्य सवनस्य उद्यत्या इत्युतो यत्यै सवितृपात्रेणेति सवितृपात्रेण वैश्वदेवमिति वैश्वदेवं कलशात् गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्राजाः वैश्वदेव इति वैश्वदेवः कलशः सविता प्रसवानामिति प्रसवानाम् ईशे यत् सवितृपात्रेणेति सवितृपात्रेण वैश्वदेवमिति वैश्वदेवं कलशात् गृह्णाति सवितृप्रसूत इति सवितृप्रसूतः एव अस्मै प्रजा इति प्रजाः प्रेति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशैर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులారాశి రాశి ఇన్ని రాసుల ఉనికి
రాశి కూటమి గలిగిన రాశి. ఆముకొను నొరపుల మెరయు అతివకు వృషభరాశి. గామిడి గుట్టు మాటల సతి కర్కాటక రాశి.
Oh